ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। इकारान्तः नपुंसकलिङ्गः शुचिशब्दः इकारान्तः नपुंसकलिङ्गः शुचिशब्दः इकारान्तः नपुंसकलिङ्गः शुचिशब्दः। प्रथमा विभक्तिः शुचि शुचिनी शुचिनी शुचि शुचिनी शुचिनी शुचि शुचिनी शुचिनी। द्वितीया विभक्तिः शुचि शुचिनी शुचिनी शुचि शुचिनी शुचिनी शुचि शुचिनी शुचिनी। तृतीया विभक्तिः शुचिना शुचिभ्यां शुचिभिः शुचिना शुचिभ्यां शुचिभिः शुचिना शुचिभ्यां शुचिभिः। चतुर्थी विभक्तिः शुचिने शुचये शुचिभ्यां शुचिभ्यः शुचिने शुचये शुचिभ्यां शुचिभ्यः शुचिने शुचये शुचिभ्यां शुचिभ्यः। पञ्चमी विभक्तिः शुचिनः शुचेः शुचिभ्यां शुचिभ्यः शुचिनः शुचेः शुचिभ्यां शुचिभ्यः शुचिनः शुचेः शुचिभ्यां शुचिभ्यः। षष्ठी विभक्तिः शुचिनः शुचेः शुचिनोः शुच्योः शुचीनां शुचिनः शुचेः शुचिनोः शुच्योः शुचीनां शुचिनः शुचेः शुचिनोः शुच्योः शुचीनां। सप्तमी विभक्तिः शुचिनी शुचौ शुचिनोः शुच्योः शुचिषु शुचिनी शुचौ शुचिनोः शुच्योः शुचिषु शुचिनी शुचौ शुचिनोः शुच्योः शुचिषु। संबोधनप्रथमा हे शुचिनी उकारान्तः नपुंसकलिङ्गः गुरुशब्दः उकारान्तः नपुंसकलिङ्गः गुरुशब्दः उकारान्तः नपुंसकलिङ्गः गुरुशब्दः।
प्रथमा विभक्तिः प्रथमा विभक्तिः गुरु गुरुणि गुरुणि गुरु गुरुणि गुरुणि गुरु गुरुणि गुरुणि द्वितीया विभक्तिः द्वितीया विभक्तिः द्वितीया विभक्तिः गुरु गुरुणि गुरुणि गुरु गुरुणि गुरुणि गुरु गुरुणि गुरुणि तृतीया विभक्तिः तृतीया विभक्तिः तृतीया विभक्तिः गुरुणां गुरुभ्यां गुरुभिः गुरुणां गुरुभ्यां गुरुभिः गुरुणां गुरुभ्यां गुरुभिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः चतुर्थी विभक्तिः गुरुणे गुरवे गुरुभ्यां गुरुभ्यः गुरुणे गुरवे गुरुभ्यां गुरुभ्यः गुरुणे गुरवे गुरुभ्यां गुरुभ्यः पञ्चमी विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्तिः गुरुणः गुरोः गुरुभ्यां गुरुभ्यः गुरुणः गुरोः गुरुभ्यां गुरुभ्यः गुरुणः गुरोः गुरुभ्यां गुरुभ्यः गुरुणः गुरोः गुरुभ्यां गुरुभ्यः षष्ठी विभक्तिः षष्ठी विभक्तिः षष्ठी विभक्तिः गुरुणः गुरोः गुरुणोः गुर्वोः गुरूणां गुरुणः गुरोः गुरुणोः गुर्वोः गुरूणां गुरुणः गुरोः गुरुणोः गुर्वोः गुरूणां सप्तमी विभक्तिः सप्तमी विभक्तिः सप्तमी विभक्तिः गुरुणि गुरौ गुरुणोः गुर्वोः गुरुषु गुरुणि गुरौ गुरुणोः गुर्वोः गुरुषु गुरुणि गुरौ गुरुणोः गुर्वोः गुरुषु सम्बोधनप्रथमा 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 हे गुरो हे गुरु हे गुरुणि हे गुरुणि हे गुरो हे गुरु हे गुरुणि हे गुरुणि हे गुरो हे गुरु हे गुरुणि हे गुरुणि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे।